अथ श्री पंचायुधस्तोत्रम्। ओम स्फुरस्सहस्रारशिखादितीव्रं सुदर्शनं भास्करकोटितुल्यं श्रुतभिषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराग्रमृष्टां गदां सदाहं शरणं प्रपद्ये। यज्ञानि नानाश्रवणासुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्यासनिवाणवर्षिः शार्ङ्गं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृक्षयापत्सु महाभयेषु इदं पठनस्तोत्रमनः कुलात्मा सुखी भवेत् तत्कृत् सर्वरक्षः। भोगे रोगभयं सुखे क्षयभयं वित्ते च राज्ञो भयं विद्यायां कलविस्तपे कर्णविरूपाद्भयं योषिति। इष्टे शोकभयं रणे रिपुभयं काये कृतान्ताद्भयं चेत्थं जन्मनिरर्थकं क्षितितले विष्णोः पदं निर्भयं विष्णोः पदं निर्भयं। हरि ओं भगवता श्रीनारायणाय नमो नमः।